स्वागतम शुभ स्वागतम सर्वेभ्यः छात्रेभ्यः। वयं द्वितीय सामयिक परीक्षायाः प्रश्नपत्रस्य अद्य विमर्शां संपादयामः। प्रिय छात्राः, इयम् अस्ति दशमी कक्षा द्वितीय सामयिक परीक्षायाः प्रश्नपत्रम्। प्रथमं तावत् एतेषां संधिं संधिच्छेदं वा कुरुता। बुद्धिर्बलवती अस्य संधिच्छेदः भवति, बुद्धिः अधिकं बलवति। सी मेनी ऑफ यू व्हाइल राइटिंग द ऑप्शन नंबर यू आर राइटिंग करेक्टली, सम ऑफ यू रिटन बलवति स्मॉल, सो इट शुड बी बुद्धिः अधिकं बलवति। द्वितीयं वज्र अधिकं आसनम् अस्य संधिः भवति, वज्रासनम्। अतीव सुलभमस्ति, सवर्ण दीर्घ संधिः भवति। वाक् अधिकं दानम् अस्य संधिः भवति, वाग्दानम्, वाग्दानम्, वाग्दानम्। एतत् किमस्ति, अत्र पश्यन्तु वाक् वा दीर्घमस्ति, अत्र व वाग्दानम् इति अस्ति। शुद्धम् उत्तरं वाग्दानम्। चतुर्थः प्रश्नः, योजकः अधिकं तत्र अस्य संधिः भवति, योजकस्तत्र। अत्र याजकस्तत्र, याजक चक्र, सो एज यू नो इट इज वेरी ईजी, योजकस्तत्र। करोना अधिकं आतंकः अस्य संधिः भवति, करोनातंकः। प्रथमं नेक्स्ट सेकंड मेन, एतेषां समासं विग्रहं वा लिखत। राजकुमारः अस्य विग्रहः भवति, राज्ञः कुमारः, राजकुमारः। तृतीयं द्वितीयं, लवः च कुशः च अस्य समस्तपदं भवति, लवः च कुशः च, लवकुशौ, आ लवकुशौ इति भवति। एवं तृतीयं, बलस्य अभावः अस्य समस्तपदं, निबलः, निर्बलः, दुर्बलः। उत्तरम् अतीव सुलभमस्ति, निर्बलः इति। गृहे तिष्ठति इति गृहस्थः, गृहे तिष्ठति इति गृहस्थः। वी हैव डिस्कस्ड दिस वेरी थरोली, बट स्टिल many of you did not write correctly. Gruhatishthati you have written, so gruhastaha is the right answer. Jivatah maranam asya vigraha vakyam, atra kim bhavati, jivat adhikam maranam, takarasya sthane nakarah, jagannathah iti vatte, jivan maranam. These are the famous words from the textbook which are quoted in the exam also, in the board exam also, same thing will be followed. You are thinking that only grammar parts are coming, no need to read the textbook, then you are wrong. Because these examples are taken from the textbook only. These are all the words are from the textbook, they are taken. All the examples either will be taken from textbook or the workbook. Trutiyam मुख्य प्रश्न, प्रकृति प्रत्यय लिखत, धैर्यवान अत्र कः प्रत्ययः, मतु प्रत्ययः। धूर्त अधिकं टाप, सा धूर्ता तत्र गम्यताम्, धूर्ता टाप आकारान्त स्त्रीलिंगे भवति, धूर्ता इति। गुरुत्वं वेरी इजी इज दैट, गुरु अधिकं त्व प्रत्ययः, अत्र त्व प्रत्ययः भवति। चतुर्थः प्रश्नः, नायिका अत्र कः प्रत्ययः, नायक अक् इत्यस्य इक् भवति, एवं टाप् प्रत्ययः भविष्यति, नायिका इत्यत्र टाप् प्रत्ययः। शीलवन्तः अत्र कः प्रत्ययः, शीलवान्, शीलवन्तौ, शीलवन्तः बहुवचने, मतु प्रत्ययः भवति। अस्माकं शीलवन्तमठ अस्ति, तस्य नाम स्वीकृत्य दत्तम् अस्तु। एतानि कर्तृकर्मवाच्यानि पूरयत, वेरी ब्यूटिफुल्, आल् आफ् यू कम्प्लीटेड् इट् करेक्ट्ली, आल् आफ् यू गाट् द फुल् मार्क्स्। हरिणः एकं डेश् पश्यति, हरिणः कर्तृवाच्ये अस्ति,
कर्मपदं लेखनीयं तस्मात् कर्मपदं द्वितीया विभक्तौ भवति व्याघ्रं डैश पुस्तकं लिख्यते लिख्यते इति क्रियापदेन ज्ञायते यत् एतत् वाक्यं कर्मवाच्ये अस्ति तस्मात् त्वया त्वया पुस्तकं लिख्यते इति भवति रामः सीताम् अत्र रामः इति कर्तृवाच्ये अस्ति तस्मात् स्मरति रामः प्रथमपुरुषे अस्ति मध्यमपुरुषे स्मरसि उत्तमपुरुषे स्मरामि भवति सो रामः सीतां स्मरति इस् गुड् डैश वचनं पाल्यते पाल्यते इस् द हिंट इट टेल्स यू दैट दिस इज इन द पैसिव वॉइस सो द कर्तृपद विल बी इन तृतीय विभक्ति हरिश्चंद्रेण वचनं पाल्यते इस द करेक्ट आंसर अगेन फिफ्थ वन छात्रेण चित्रं डैश अगेन छात्रेण इस तृतीय विभक्ति सो इट इज कर्मवाच्यम सो अत्र रच्यते छात्रेण चित्रं एकवचने अस्ति छात्रेण चित्रं रच्यते वेरी हैप्पी समयः सर्वैः सम्यक् लिखितः अस्ति अहं सपाद अष्टवादने छात्रः सार्ध सप्तवादने भोजनं खादन्ति छात्राः सपाद पञ्चवादने ऐ हैव करेक्टेड इट ऑन द एग्जाम डे सपाद पञ्चवादने छात्राः सार्ध नववादने सदने पठन्ति पञ्चमं छात्राः सार्ध दशवादने निद्रन्ति एतानि अव्यय सर यस एवरीवेयर सपाद द्वि इज देयर सर व्हाट इज दैट सर सपाद द्विवादने वन ऑप्शन हम हां नेक्स्ट अव्यय पदानि वेयर यू आर मेकिंग द मिस्टेक्स माय डियर बॉयज कुक्कुराः डैश बुक्खन्ति कुक्कुराः उच्चैः बुक्खन्ति डॉग्स बार्क वेरी लाउडली डैश व्याघ्रत्रयं दत्तं पुरा अधुना मीन्स नौ वृता मीन्स वेस्ट पुरा मीन्स वन्स अपॉन ए टाइम डैश तृप्तस्य भोजनं वृथा वृथा वृष्टिः समुद्रेषु वृथा तृप्तस्य भोजनं वृथा दीपो दिवापि च दिस् इज द वेरी फेमस श्लोक फॉर वृथा फ्रॉम दिस श्लोक Always the example is taken. Vyadha, it is waste to give food for one who has already had. Vyadha dash mrugam ahanat. Vyadha sahasa mrugam ahanat. Sabha arabda dash kola halena. See, always kola halena chintaya vilkam for alam. These are all the very famous things which are given here. Etani vakyani samshodayata prakritai eva sharanam prakritihi eva sharanam. This is a textbook sentence. Yuyam api guda pradesham gachati gachatha. This is also taken from the textbook. Vayam tasya namadheyam. So in the textbook, aham tasya नामधेयं जानामि इति लवः वदति वयं तस्य नामधेयं जानीमः वेन् वयं कम्स् आटोमेटिकलि महाविल्कम् दट् यू हेव् टु नो अनयोः डैश् समरूपः कुमारस्य अस्ति अनयोः इति विशेषणम् अस्ति विशेष्यं कुमारयोः माता अभ्यधिका कृपा दिस् इस् आल्सो फ्रम् दि टेक्स्ट् बुक् सेण्टेन्स् मातुः अभ्यधिका कृपा दट्स् वे इट् इस् टोल्ड् दट् यू हेव् टु रीड् द टेक्स्ट् बुक् थरोलि इट् विल् हेल्प् यु प्रश्ननिर्माणं पश्यन्तु समयः अपि अवेला स्यात् कः समयः पुल्लिङ्गे अस्ति भार्या पितृगृहं प्रति चलिता पितृगृहं स्थानम् अस्ति कुत्र इति भवति अपत्येषु सप्तमी विभक्तिः भवति चेत् कुत्र इति आगच्छति यदि विभक्तिः नास्ति चेत् कुत्र इति नगरेषु ग्रामेषु विद्यालयेषु भवनेषु सदनेषु
यत्र भवति कुत्र इत्येव भवद्भिः लेखनीयं भवति. कृच्छ्रेण, कृच्छ्रेण कथं, पठनेन कृच्छ्रेण सम्पूर्णं कथं भारम् उद्वहति इति. सहर्षं वृषभौ नीत्वा गृहमगात्, वृषभौ कौ, अतीव सुलभम् अस्ति. नवमं तनुः पेषयत्, अस्य शब्दार्थः अस्ति तनुः. ऐ हेव् टोल्ड् यू मेनी टैम्स्, तनुः नाम शरीरम्. ऐ थिङ्क् बिफोर् द एग्साम् डे आल्सो वी हेव् रिहार्सल्ड् दिस्. नेक्स्ट्, माम् अत्तुं कलहायमानौ. अत्तुम्, अत्र तुमुन् प्रत्ययः अस्ति. सी इफ् यु सी दिस् ग्रामर् पायिण्ट् यू केन् रैट् ईज़िलि. अत्तुं तुमुन् प्रत्ययः, खादितुं तुमुन् प्रत्ययः. कान्तारे अस्य शब्दार्थः भवति. कान्तारे फस्ट् लेसन् इट् सेल्फ्. कान्तारः नाम वनं, काननम्, अरण्यं. प्रस्तरः अस्य शब्दार्थः भवति. प्रस्तर, प्रस्तरतरु, गुल्माः, प्रस्तरतले न पिष्टाः भवेयुः. प्रस्तरः नाम पाषाणं, शिला. तूर्णम् अस्य शब्दार्थः भवति. तूर्णम्, ऐ टोल्ड् यू वैल् टीचिङ्ग् आल्सो दिस् इस् वेरि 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 इम्पार्टेण्ट्. तूर्णं नाम शीघ्रम् इति अर्थः भवति. अनन्तरम् अन्तिमः प्रश्नः, अत्र भार्या बुद्धिमती आसीत्, अत्र कर्तृपदं किम्? कर्तृपदं भार्या. व्याघ्रत्रयं दत्तम्, अत्र विशेषणपदं किम्? व्याघ्रत्रयम् इति विशेषणं, दत्तम् इति विशेष्यम्. अनुकरणीयः समुदाचारः, अत्र विशेषणपदं किम्? अनुकरणीयः इति विशेषणं, समुदाचारः इति विशेष्यम्. तस्याः द्वे नामनि. सी वन्स् अगेन् दीस् आर् आल् द टेक्स्ट् बुक् सेण्टेन्सस्. द्वे नामनि, द्वे इति विशेषणपदं, नामनि इति विशेष्यपदम्. दुर्वहं जीवितं, दुर्वहमत्र जीवितं जातं, प्रकृतिरेव शरणम्. अत्र जीवितम् इति विशेष्यं, दुर्वहम् इति विशेषणम्. एवं सर्वेषामपि 50 प्रश्नानाम् उत्तराणि दत्तानि सन्ति. इफ् एनी डौट्स् आर् देर् यु आर् मोस्ट् वेल्कम् टु आस्क् युवर् डौट्स्. यस् निखिल्, एनी डौट्? No, no, sir. No. Everything you got correctly now? Yes, sir. Yes. Ravitaj? Yes, sir. Yes, sir. No, no more doubts? No. Sankalp? No doubts. No doubts. Good. Abhimanyu? No doubts, sir. No doubts. Thank you. Sir, so only doubt is here, sir. If you'll get time, you will kindly download it. Definitely, definitely. That I will do. Please, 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 sir. No, no problem. Karthik, any doubt? If this time my paper didn't print out well, I'll send through practice emails. Okay, okay, okay. Otherwise, you people send to my... Sorry. WhatsApp? This is the set B. For the examination section, we have given... 2 sets. So it has. So still 6 minutes are there for recording. Okay, Abhimanyu Singh, read the first main one. Abhimanyu? Gone. Abhimanyu. Nasti. Pratyush Pandey, read first main. Yes, sir. Edesham sandhim, sandhim atva sandhim, vichedam vakurukta. First one. Buddhir balalati, asya sandhi vichedam bhavati. Please give the direct answer.
तर्की सर बुद्धि ही अधिकम बलवती सर यस सेकंड वज्र अधिकम आसनम सर आसन वज्र आसनम गुड थर्ड वन वाक अधिकम दानम सर वाक दानम सर करेक्ट फोर्थ वन योजकः अधिकम तत्र योजकः तत्र आसन गुड वेरी गुड वेरी गुड कार्तिक पटेल कैन यू रीड द सेकंड वन यस सर एतेषां समासः अथवा विग्रहः राजकुमारः राघवः कुमारः उत्तमम् लवः कुशं समीचीनम् बलस्य अभावः निर्बलं निर्बलः उत्तमं गृहे तिष्ठति इति गृहस्थः उत्तमं जीवतः मरणं जीवतः मरणं न जीवन मरणं समीचीनं समीचीनं रवितेज यस सर हां पठतु धैर्यवान् अत्र कः प्रत्ययः मत्तु साधूर्त अधिकं ताप तत्र गम्यतां धूर्ता आसन समीचीनं गुरुत्वम् अत्र कः प्रत्ययः त्व प्रत्ययः सर ई नायिका अत्र कः प्रत्ययः आसन ताप शीलवंतः अत्र कः प्रत्ययः मतु प्रत्ययः समीचीन नेक्स्ट संकल्प यस सर हां पठतु हरिणः हरिणः एकम डैश पश्यति आंसर इज आसर व्याघ्रम सम्यक डैश पुस्तकम लिख्यते आंसर इज त्वया सम्यक थर्ड वन रामः सीतां डैश आंसर इज स्मरति सम्यक डैश वचनम पाल्यते आंसर इज हरिश्चंद्रेण सम्यक छात्रेण चित्रं डैश आंसर इज रचयते वेरी गुड वेरी गुड हां अमर अक्कलवाडी अस्तु सर हां पठ अहम् सार्ध अष्टवादने संस्कृतं पठामि सपाद 8:15 सपाद छात्राः सार्ध सप्तवादने भोजनं खादन्ति छात्राः सपाद पञ्चवादने क्रीडन्ति छात्राः सार्धनववादने पठन्ति छात्राः सार्धदशवादने निद्रन्ति समीचीनं कः अस्ति निखिल वृत्तात् तृप्तस्य भोजनम्
व्याघ्रः सहसा मृगम् आहनत् सभा आरब्धा अलं कोलाहलेन वेरी गुड नेक्स्ट वन सिक्स्थ वन हू विल डू सेवेंथ वन वाक्य संशोधन कह करोति अस्तु प्लीज प्लीज फर्स्ट वन प्रकृतेहि एव शरणम् इट इज प्रकृतिः प्रकृति समीचीनम् यूएमपी गूड प्रदेश गच्छति गच्छत आंसर इज गच्छत वयम् तस्य नामधेयम् जानीमः सम्यक् अनयोः कुमारयोः समरूपः मातुः अभ्यधिका कृपा सम्यक् यस् रवितेज प्रश्ननिर्माणं पठतु यस् सर् प्लीस् समयः अपि कः कः अपि अवेला स्यात् भार्या पितृगृहं प्रति चलता पुत्र पुत्र अपत्येषु जननी तुल्यवत्सला पुत्र सः वृक्षेण भारं वहति कथं कथं सम्यक् सहर्षं वृषभौ नीत्वा गृहम् आगात् कौ कौ सम्यक् लास्ट वन आई थिंक स्टिल टू मोर कार्तिक पाटिल वदतु भो प्रेजेंट सर वदतु पठतु तन्नु पेशयत् शरीरं माम् अत्तुं कललायमानौ पूर्णं नास्ति अत्तुं खादितुं कान्तारे वने प्रस्तरः पाषाणं तूर्णं शीघ्रं शीघ्रं यस् लास्ट वन कः पठति पठति करेक्ट व्याघ्रत्रयं गुड सम्यक् तस्य द्वे नामनि अत्र विशेषणपदं किं द्वे दुर्वहं जीवितम् अत्र विशेषणपदं किं दुर्वहं सम्यक् सम्यक् धन्यवादः सम्यक्